संस्कृत आमोदः दशमी कक्षा. विद्यार्थ्यांना कृतीपत्रिकेमध्ये लेखन कौशलम हा विभाग आहे तो 5 गुणांचा आहे. यामध्ये निबंध लेखनासाठी वाक्य वैशिष्ट्यपूर्ण व शुद्ध लेखनाच्या नियमानुसार योग्य असावीत. प्रथमः निबंधः मम प्रियः खगः. कोकिलः मम प्रियः खगः. वसंत ऋतौ तस्य पूजनं श्रूयते अस्माभिः. खगः तु क्वचित् एव दृश्यते. कोकिलः काकः इव कृष्णः. केनचित् आङ्ग्लकविना लिखितं हे कोकिल त्वं न खगः त्वं ध्वनिः. सत्यमेव तत्. कोकिलस्य एषः एव गुणः मह्यम् अतीव रोचते. कोकिलः जनान् नन्दयति परं स प्रसिद्धिविमुखः. द्वितीयः निबन्धः मम प्रियः उत्सवः रक्षाबन्धनं. प्राचीनकाले रक्षाबन्धनं राजकुलेषु एव प्रचलितम् आसीत्. एतस्य महत्त्वं पौराणिककथासु ऐतिहासिककथासु च वर्णितं विद्यते. श्रावणमासस्य शुद्धपक्षे पूर्णिमायां भगिनी स्वबन्धोः मणिबन्धे रक्षाकङ्कणं बध्नाति. तदा सा तम् एवं वदति इव माम् इव राष्ट्रस्य सर्वाः भगिनीः सर्वसङ्कटेभ्यः रक्ष. एवंविधं स्नेहसूत्रमयं बन्धनं दृढं भवति. एतेन रक्षाबन्धनेन सबला दुर्बलान् रक्षन्तु सर्वेषां च मङ्गलं भवतु इति गच्छन्ति खलु भारतीयाः. कीदृशी उदात्तभावना सूच्यते एतेन उत्सवे. तृतीयः निबन्ध मम प्रिया भाषा. संस्कृतभाषा मम प्रिया भाषा अस्ति. संस्कृतभाषा प्राचीना भाषा अस्ति. संस्कृतभाषायां बहूनि सुभाषितानि सन्ति. सुभाषितानि गेयानि मधुराणि च अस्ति. संस्कृतभाषायां बहवः कवयः सन्ति. संस्कृतभाषा अध्ययनेन सर्वभाषा अध्ययनं सुकरं भवति. वक्तृत्वकलायां निपुणतासम्पादनार्थं संस्कृतभाषा अतीव उपयुक्ता अस्ति. धन्यवादः.